बोल गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। ओम श्री राधा कृष्णाभ्याम नमः। श्रीमद्भागवते तृतीये स्कन्धे अथ तृतीयो अध्यायः। उद्धव उवाच ततः स आगत्य पुरं स्वपित्रोः चिकीर्षया बलदेवसंयुतः निपात्य तुङ्गाद्रिपुयूथनाथं हतं व्यकर्षद्व्यसुमोजशौर्यम् सान्दीपनेः सकृत्प्रोक्तं ब्रह्माधीत्य सविस्तरं तस्मै प्रादाद्वरं पुत्रं मृतं पञ्चजनोदरात् समाहुताः भीष्मककन्यया ये श्रियः सवर्णेन बभूष ऐषां गान्धर्ववृत्त्या मिषतां स्वभागं जह्रे पदं मूर्ध्नि दधत्सुपर्णः ककुद्यतो विद्धनसोदमित्वा स्वयंवरेणाग्नजितिमुवाह तद्भग्नमानानपि गृध्यतुज्ञान् जघ्ने क्षतः शस्त्रभृतः स्वशस्त्रैः प्रियं प्रभुर्ग्राम्य इव प्रियाया विधित्सुरार्च्छद द्युतरुं यदर्थे वज्रयाद्रवतं सगणोरुषान्धः क्रीडामृगो नूनमयं वधूनां सुतं रथेखं वपुषाग्रसन्तं दृष्ट्वा सुनाभोन्मथितं धरेत्र्या आमन्त्रितस्तत्तनयाय शेषं दत्त्वा तदन्तः पुरमाविवेश तत्राहृतास्ता नरदेवकन्याः कुजेन दृष्ट्वा हरिमार्तबन्धुम् उत्थाय सद्यो जग्रहुः प्रहर्ष व्रीडानुरागप्रहितावलोकैः आशां मुहूर्त एकस्मिन् नानागारेषु योषितां सविधं जग्रहे पाणीन् अनुरूपः स्वमायया तास्वपत्यान्यजनयदात्म तुल्यानि सर्वतः एकैकस्यां दश दश प्रकृतेर्विभूभूषया कालमागधसाल्वादेन नीकैरुन्धतः पुरम् अजिघनस्त्वयं दिव्यं सपुंसां तेज आदिशत् शम्बरं द्विविधं बाणं मुरं बल्वलमेव च अन्याश्च दन्तवक्त्रादीन् बधित्कांश्च घातयत् अथ ते भ्रातृपुत्राणां पक्षयोः पतितान् नृपान् चचाल भूः कुरुक्षेत्रं येषामापततां बलैः सकर्णदुःशासनसौबलानां कुमन्त्रपाकेन हतश्रियायुषं सुयोधनं सानुचरं शयानं भग्नोरुमुर्व्यां ननन्द पश्यन् क्रियान् भुवोऽयं क्षपितोरुभारो यद्रोण भीष्मार्जुन भीममूलैः अष्टादशाक्षोहिको मदंशैरास्ते बलं दुर्विषहं यदूनां मिथो यदैषां भविता विवादो मद्वा मदाताम्रविलोचनानां तेषां वधोपाययानतोऽन्यो मय्युद्यतेऽन्तर्दधते स्वयं स्म। एवं संचित्य भगवान् स्वराज्ये स्थाप्य धर्मजं नन्दयामास सुहृदः साधूनां वर्त्मदर्शयन् उत्तरायां धृतः पूर्वोर्वशः साध्वभिमन्युना स वै द्रोणयस्त्र सञ्छिन्नः
पुनर्भगवता धृतः अजायद्धर्मश्रुतमश्वो मेधैस्त्रिभिर्विभुः सोऽपि क्षमा मनुजैः रक्षन् रेमे कृष्णमनुव्रतः भगवानपि विश्वात्मा लोकवेदपथानुगः कामांसि सेवेद्वावर्तयां शक्तः साङ्ख्यमास्थितः स्निग्ध स्मित अवलोकेन वाचा पीयूषकल्पया चरित्रेणान्वद्येन श्रीनिकेतेन चात्मना इमं लोकममुं चैव रमयन् सुतरां यदून् रेमे क्षणदया दत्तं क्षणस्त्रीक्षणसौहृदः तस्यैवं रममाणस्य संवत्सरगणान् बहून् गृहमेधेषु योगेषु विरागः समजायत दैवाधीनेषु कामेषु दैवाधीनः स्वयं पुमान् को विश्रम्भेत योगेन योगेश्वरम् अनुव्रत पुर्यां कदाचित् क्रीडद्भिर्तर्यदुभोजकुमारकैः कोपिता मुनयः शेपुर्भगवन्मतकोविदाः ततः कतिपयैर्मासैर्वृष्णिभोजान्धकादयः ययुः प्रभासं संहृष्टा रथैर्देव विमोहिताः तत्र स्नात्वा पितॄन् देवान् ऋषीश्चैव तदम्भसा तर्पयित्वाथ विप्रेभ्यो गावो बहुगुणा ददुः हिरण्यं रजतं शय्यां वासांस्य जिन्कम्बलान् यानं रथानिभान् कन्या धरां वृत्तिकरीमपि अन्नं चोरुरसं तेभ्यो दत्त्वा भगवद् अर्पणं गोविप्रार्था शवः शूरः प्रणेमुर्भुवि मूर्धविः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीये स्कन्धे विदुर उद्धव संवादे तृतीयो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ चतुर्थो अध्यायः। उद्धव उवाच अथ ते तदनुज्ञाता भुक्त्वा पीत्वा च वारुणीं तया बिभ्रंसितज्ञाना दुरुक्तैर्मं पश्प्रशुः तेषां मैरेयदोषेण विस्मीकृतचेतसां निम्लोचतिरवावासीत् वेणूनामिव मर्दनम् भगवान् स्वात्ममायाया गतिं तामवलोक्य सः सरस्वतीम् उपस्पृश्य वृक्षमूलमुपाविशत् अहं चोक्तो भगवता प्रपन्नार्तिहरेण हा बदरीं त्वं प्रयाहीति स्वकुलं सञ्जिहीर्षुणा अथापि तदभिप्रेतं जानन्नहमरिन्दं पृष्ठतोऽन्वगमं भर्तुः पादविश्लेषणाक्षमः अद्राक्षमेकुमासीनं विचिन्वन् दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतनं श्यामावदातं विरजं प्रशान्तारुणलोचनं दोर्भिश्चतुर्भिर्विदितं पीतकौशाम्बरेण च वाम ऊरावधिश्रुत्य दक्षिणाङ्गघ्रीशरोरुहम् अपाश्रितार्भकाश्वत्थं कृशं त्यक्तपिप्पलं
तस्मिन् महाभागवतो द्वैपायन सुहृत्सखा लोकाननुचरन् सिद्ध आशसाद यदृच्छया तस्यानुरक्तस्य मुनिर्मुकुन्दः प्रमोदभावान्तकन्धरस्य आशन्वतो मामनुरागहास समीक्षया विश्रम्यन्नुवाच। श्री भगवान उवाच वेदाहमन्तर्मनसीप्सितं ते ददामि यत्तद् दुर्वापमन्यैः सत्रे पुरा विश्वसृजां वसूनां मत्सिद्धिकामेन वसो त्वयेष्टः स एष साधोश्चर्मो भवानाम् आसादितस्ते मदनुग्रहो यत् यन्मां नरलोकान् रह उत्सृजन्तं दिष्टया ददृश्वान् विशदानुवृत्त्या पुरा मया प्रोक्तमजायनाभ्ये पद्मे निसन्नाय ममादिसर्गे ज्ञानं परं मन्महिमावभासं यत् सूरयो भागवतं वदन्ति इत्याद्रतोक्तः परमस्य पुंसः प्रतिक्षणानुग्रहभाजनोऽहं स्नेहोत्थरो मा स्खलिताक्षरस्तं मुञ्चच्छुचः प्राञ्जलिरावभासे कोऽन्वीसते पादसरोजभाजां सुदुर्लभोऽर्थेषु चतुष्वपीह तथापि नाहं प्रवृणोमि भूमन् भवत्पदाम्भोजनिसेवनोत्सुकः। इस श्लोक को फिर से पढ़ देते हैं। कोऽन्वीसते पादसरोजभाजां सुदुर्लभोऽर्थेषु चतुष्वपीह तथापि नाहं प्रवृणोमि भूमन् भवत्पदाम्भोजनिसेवनोत्सुकः। कर्माण्यनिहस्य भवो भवस्यते दुर्गाश्रयोऽथारि भयात् पलायनं कालात्मनो यत् प्रमदायुताश्रयः स्वात्मन्रतेः खिद्यति धीर्विदामिह मन्त्रेषु मां वा उपहूय यत्त्वं कुण्ठिताखण्डसदात्मबोधः प्रच्छे प्रभो मुग्ध इवा प्रमत्तः तन्नो मनो मोहयतीव देव ज्ञानं परं स्वात्मरहः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम् अपि क्षमं नो ग्रहणाय भर्तर्वदाञ्जसा यत् व्रजनं तरेम इत्यावेदिताहादाय मह्यं सा भगवान् परः आदिदेशा अरविन्दाक्ष आत्मनः परमां स्थितिं स एव माराधितपादतीर्थात् दधीत तत्त्वात्मविबोधमार्गः प्रणम्य पादौ परिवृत्य देवम् इहागतोऽहं विरहातुरात्मा सोऽहं तद्दर्शनाह्लादवियोगार्तियुतः प्रभो गमिष्ये दयितं तस्य बदर्याश्रममण्डलं यत्र नारायणो देवो नरश्च भगवान् ऋषिः मृदुतीव्रं तपोदीर्घं ते पाते लोकभावनौ। श्री शुक उवाच इत्युद्धवादुपाकर्णे सुहृदां दुस्सहं वधं ज्ञानेनाशमयच्छत्ता शोकमुत्पतितं बुधः इत्युद्धवादुपाकर्णे सुहृदां दुस्सहं वधं ज्ञानेनाशमयच्छत्ता शोकमुत्पतितं बुधः सतं महाभागवतं व्रजन्तं कौरवर्षभः विश्रम्भादव्यधत्तेदं मुख्यं कृष्णपरिग्रहे। विदुर उवाच
ज्ञानं परं स्वात्मरहः प्रकाशं यदाह योगेश्वर ईश्वरस्ते वक्तुं भवान्नोर्हति यद्धि विष्णुर्भृत्याः स्वभृत्यार्थकृतश्चरन्ति। उद्धव उवाच ननु ते तत्त्वसंराध्ये ऋषिः कौशार्वोऽन्ति मे साक्षात् भगवतादिष्टो मर्त्यलोकं जिहासता। श्री शुक उवाच इति सह विदुरेण विश्वमूर्ते इति सह विदुरेण विश्वमूर्तेर्गुणकथया सुधया प्लावितोरुतापः क्षणमिव पुलिनीयमश्वशुस्तां समुषित औपगविर्निशां ततो गात। राजोवाच निधनम् उपगतेषु वृष्णिभोजेषु अधिरथयूथपयूथ पेषु मुख्यः स तु कथं वसिष्ठ उद्धवो यद् हरिरपि तत्यज आकृतिं त्रयधीशः। श्री शुक उवाच ब्रह्म सा पापदेशेन कालेनामोघवाञ्छितः संहृत्य स्वकुलं नूनं त्यक्ष्यन्देहमचिन्तयत् अस्मान् लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हत्युद्धव एवाध्या सम्प्रत्यात्मवतां वरः नोद्धवोऽन्वपि मन्यूनो यद्गुणैर्नार्दितः प्रभुः अतो मद्व्यूनं लोकं ग्राहयन्निह तिष्ठतु। एवं त्रिलोकगुरुणा सन्दिष्टः शब्दयोनिना बदर्याश्रमासाद्ये हरिमीजे समाधिना विदुरोऽप्युद्धवात् श्रुत्वा कृष्णस्य परमात्मनः क्रीडयोपात्तदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विक्लवात्मनाम् आत्मानं च कुरु श्रेष्ठ कृष्णेन मनसेक्षितं ध्यायन् गते भागवते रुरोध प्रेम विह्वलः कालिन्द्याः कतिभिः सिद्ध अहोभिर्भरतर्षभः प्रापद्यत स्वः सरितं यत्र मित्राश्रुतो मुनिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीय स्कन्धे विदुर उद्धव संवादे चतुर्थो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ पंचमो अध्यायः। श्री शुक उवाच द्वारिद्युन्नद्या ऋषभः कुरूणां मैत्रेयमासेन मगाधबोधं छत्तोपश्रुत्याच्युतभावो शुद्धः पप्रच्छ सौशील्यगुणाभितृप्तः। श्री विदुर उवाच सुखाय कर्माणि करोति लोको न तैः सुखं वान्यदुपरमं वा विन्देत भूयस्तदेव दुःखं यदत्र युक्तं भगवान् वदेन्नः जनस्य कृष्णाद् विमुखस्य दैवात् धर्मशीलस्य सुदुःखितस्य जनस्य कृष्णाद् विमुखस्य दैवात् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य तत्साधुवर्यादिस्वर्त्मशम्नः संराधितो भगवानेन पुरुषां हृदि स्थितो यच्छति भक्तिपूते ज्ञानं स तत्त्वाधिगमं पुराणं करोति कर्माणि कृतावतारो यान्यात्
यान्यात्मतन्त्रो भगवांस्त्रैधीशः यथा सर्जाग्र इदं निरीहः संस्थाप्य वृत्तिं जगतो विधत्ते यथा पुनः स्वेख इदं निवेश्य शेते गुहायां सन्निवृत्तवृत्तिः योगेश्वराधीश्वर एक एतद् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विधत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृष्यत्यपि शृण्वतां नः शुश्लोकमौलेशचरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथो लोकान् लोकान् सह लोकपालान् अचिक्लपद्यत्र हि सर्वशत्वनिकायभेदोऽधिकृतः प्रतीतः येन प्रजानामुत आत्मकर्म रूपाभिधानां च भेदां व्यधत्त नारायणो विश्वसृडात्मयोनिरेतच्चनो वर्णय विप्रवर्ये परावरेषां भगवन् व्रतानि श्रुतानि मे व्यासमुखाद्भीक्षणम् अत्रप्नुम क्षुल्लसुखावहानां तेषामृते कृष्णकथामृतौघात् कस्त्रप्नुयात्तीर्थपदोभिधानात् सत्रेषु वः शूरभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातो भवप्रदां गेहरतिं छिन्नति मुनिर्विवक्षुर्भगवद्गुणानां सखापि ते भारतमाह कृष्णः यस्मिन् नृणां ग्राम्यसुखानुवादैर्मतिर्गृहीतानु हरेः कथायां सा श्रद्धानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरेः पदानुस्मृतिर्निवृत्तस्य समस्तदुःखात्यमाशु धत्ते ताञ्चोच्य शोच्यान् विदोऽनुशोचे हरेः कथायां विमुखानघेन क्षीणोति देवो निमिषस्तु येषाम् आयुर्वृथावात् गतिस्मृतीनाम् तदस्य कौशारवसर्मदातुर्हरेः कथामेव कथासुसारम् उद्धृत्य पुष्पेभ्य इवार्तबन्धो शिवाय नाम कीर्ततीर्थकीर्तेः स विश्वजन्मस्थितिसंयमार्थे कृतावतारः प्रगृहीतशक्तिः चकार कर्माण्ययति पुरुषाणि यानीश्वरः कीर्तयतानि मह्यम्। श्री शुक उवाच स एवं भगवान् पृष्टः क्षत्रा कौशारविर्मुनिः पुंसां निःश्रेयसार्थेन तमाह बहुमानयन्। मैत्रेय उवाच साधु पृष्टं त्वया साधो लोकान् साध्वनुग्रहणता कीर्तिं वितन्वता लोके आत्मनोधोक्षजात्मनः अधोक्षजात्मनः नैतच्चित्रं त्वयि छत्रर्बादरायण वीर्यजे गृहीतोऽन्यन्यभावेन यत्त्वया हरिरीश्वरः माण्डव्यशापात् भगवान् प्रजासंयम्नो यमः भ्रातुः क्षेत्रे भुजस्यायां जातः सत्यवती सुतात् भवान् भगवतो नित्यं सम्मतः सानुकस्य च यस्य ज्ञानोपदेशाय मादिशद्भगवान् व्रजन् अथ ते भगवल्लीला योगमायोपबृंहिताः विश्वस्थित उद्भवान्तार्था वर्णयाम्यनुपूर्वशः।
भगवानेक आसेदमग्र आत्मात्मनां विभुः आत्मा आत्मनां विभुः आत्मेच्छानुगतावात्मा नानामत्युपलक्षणः स वा एष तदा द्रष्टा नापश्यद् दृश्यमेकराट् मेने सन्तमिवात्मानं सुप्तशक्तिर्सुप्तदृक् सा वा एतस्य संद्रष्टुः शक्तिः सदसदात्मिका माया नाम महाभाग ययेदं निर्ममे विभुः कालवृत्त्या तु मायायां गुणमय्यामधोक्षजः पुरुषेणात्मभूतेन वीर्यमाधत्त वीर्यवान् ततो भवन्महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञानात्मात्मदेहस्थं विश्वं व्यञ्जस्तमोनुदः सोऽप्यंश गुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा विश्वस्यास्य शिश्रक्षया महत्तत्त्वाद्विकुर्वाणाद् हन्तत्वं व्यजायत कार्यकारणकर्तात्मा भूतेन्द्रियमनोमयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा अहं तत्त्वादिविकुर्वाणान् मनोवैकारिकाद्भूत वैकारिकाश्च ये देवा अर्थाभिव्यञ्जनं यतः तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादिर्यतः खं लिङ्गमात्मनः कालमायांसयोगेन भगवद्वीक्षितं नभः नवशोऽनुश्रुतं स्पर्शं विकुर्वन्निर्ममेनिलम् अनिलोऽपि विकुर्वाणो नवशोरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिर्विकुर्वत्परवीक्षितम् आधत्ताम्भोरसमयं कालमायांशयोगतः ज्योतिषाम्भोनुसंसृष्टं विकुर्वद्ब्रह्मवीक्षितं महीं गन्धगुणामाधात् कालमायांशयोगतः भूतानां नभादीनां यद्यभव्यावरावरं तेषां परानुसंसर्गाद् यथासङ्ख्यं गुणान् विदुः एते देवाः कला विष्णोः कालमायांसलिङ्गिनः नानात्वात् स्वक्रियानिशाः प्रोचुः प्राञ्जलयो विभुं देवा ऊचुः नमां ते देवपदारविन्दं प्रपन्नतापोपशमात्पत्रं यन्मूलकेता यद्योञ्जशोरु संसारदुःखं बहिरुत्क्षिपन्ति धाता यदस्मिन् भव ईश जीवाः तापत्रयेणोपहता न शर्म आत्मन्लभन्ते भगवस्त्वदाङ्घ्रि आत्मन्लभन्ते भगवस्त्वदाङ्घ्रि आत्मन्लभन्ते भगवस्तवाङ्घ्रि छायां सविद्यामत आश्रयेम मार्गन्ति यत्ते मुखपद्मनीडैः छन्दः सुपर्णैर्षयो विविक्ते यस्याघमर्षौद सरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः यदृच्छ्रद्धया श्रुतवत्या च भक्त्या समृञ्जमाने हृदयेऽवधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम
तेऽङ्घ्रिसरोजपीठं विश्वस्य जन्मस्थिति संयमार्थे कृतावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छति भयं स्वपुरुषाम् यत्सानुबन्धे सति देहगेहे ममाहमित्यूढतुराग्रहाणां पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन्पदाब्जम् तान् वै ह्यसद्वृत्तिभिरक्षिभिर्यै पराहृतान्तर मनसः परेश अथो न पश्यन्त्युरुगाय नूनं ये ते पदन्यासविलासलक्ष्ण्याः पापेन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशयाये वैराग्यसारं प्रतिलभ्य बोधं यथाञ्जसान्वीयुर्कुण्ठदेष्ण्यम् तथा परे चात्मसमाधियोग बलेन जेत्वा प्रकृतिं बलिष्ठां त्वामेव धीराः पुरुषं विशन्ति तेषां श्रमः स्यान् न तु सेवया ते तत्ते वयं लोकशिश्रक्षयाद्य त्वयानुसृष्टास्त्रिभिरात्मभिः स्म सर्वे वियुक्ता स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिहर्तवे ते यावद्बलिं तेजहराम काले यथा वयं चान्मदाम यत्र यथोभयेषां त इमे हि लोका बलिं हरन्तोन्मदन्ते नूहाः त्वं नः शूराणामसि सान्वयानां कूटस्थ आद्यः पुरुषः पुराणः त्वं देवशक्त्यां गुणकर्मयोनौर्तस्त्वज्जायां कविमादधेजः ततो वयं सत्प्रमुखा यदर्थे बभूविवात्मन् करवाम किं ते त्वं नः स्वचक्षुः परिदेहि शक्त्या देवक्रियार्थे यद् अनुग्रहाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे पंचमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्। श्री सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। अपने गुरु माता पिता की जय। संत समाज की जय। जय जय श्री सीताराम, जय जय श्री राधे। हर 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 महादेव। तदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्।